हिरण्यवर्णां हरिणीं सुवर्णरजदक्षजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां महावह जातवेदो लक्ष्मीमनभाविनीं यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् अस्थिनाथप्रबोधिनीं श्रियं देवीमुपक्वहे श्रीर्मा देवी रुषताम् कांसोस्मितां हिरण्यप्राहारामार्त्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिव वक्त्रये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं त्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्वेणशतां त्वां वृणे आदित्यवर्णे तपसो दिशातो वनस्पतिस्तपवृक्षोदबिल्वः तस्य फलानि तपसानुदन्त् मायान्तराया च भाग्याः लक्ष्मीः उपैतु मां देवशः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमर्त्यं ददातु मे क्षुप्तिभाषामलामचेष्टामलक्ष्मीं नाशयाम्यहम् अभूतिमसरुद्धं च सर्वार्निर्नुत मे गृहात् गन्धद्वारान् दुरादर्शां नित्यपुष्टान् करिषिणीम् ईश्वरीं सर्वभूतानां तामिव वक्वये श्रियं मनसः काममाहूतिं वचः सत्यमसीमहि पशूनां रूपमन्यश्च मयि स्त्रियतां यशः गर्दवेन प्रजा भूता वै शम्भव गर्दमा श्रियं भाषय मे कुले मातरं पद्ममालिनीम् आपत्प्रचन्दसिद्धानि चिग्लीतवशमे गृहे ईशदेवीं मातरं त्रियं भाषय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां महावह जातवेदो लक्ष्मीं मनपहामिनीं यस्यां हिरण्यं प्रबोधं गावोदस्योऽश्वान् विन्देहं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो